इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः युवराज भट्टराई। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्रीनरेन्द्र मोदी अद्य सायं ब्राजील देशस्य राष्ट्रपतिना साकं प्रतिनिधिमण्डलस्तरीयां मन्त्रणां विधास्यति। बिहारे महिलाभ्य आरक्षित सर्वकारीय वृत्तिषु राज्य सर्वकारेण डोमिसाइल इति स्थायि निवास प्रमाणपत्र नीतेः क्रियान्वयनं निर्णीतम्। सहैव यूनां सर्वांगीण विकासाय यूथ कमीशन इति आयोगोऽपि रचितः। ऋतुविज्ञान विभागेन उक्तं यत् आगामिषु 4 दिवसेषु देशस्य वायव्य भागेषु पश्चिमतटेषु च निरन्तरं प्रचण्ड वृष्टेः सम्भावना वर्तते। अमेरिकायाः टेक्सास नगरे दुरापन्ने प्रचण्ड जलप्लवे मृतकानां संख्या 100तोऽप्यधिका जाता। अन्वेषणाभियानं 4थे दिवसेऽपि प्रवर्तते तमाम्। अपि च स्पेन देशस्य मैड्रिड नगरे आयोक्ष्यमाणायाः लक्ष्यवेधन विश्वचषक स्पर्धाया 4थे चरणे दीपिका कुमारी एशिया क्रीडा स्वर्णपदक विजेत्री ज्योति सुरेखा वेन्नम च भारतस्य प्रातिनिध्यं करिष्यत। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्रीनरेन्द्र मोदी ब्राजील देशस्य राष्ट्रपतिना साकं प्रतिनिधिमण्डलस्तरीयां मन्त्रणां करिष्यति। द्वैपाक्षिक सम्भाषणे व्यापार, रक्षा, ऊर्जा, अन्तरिक्ष, प्रौद्योगिकी, कृषि, स्वास्थ्य सहितेषु जनानां मध्ये सम्पर्क संवर्धनेन साकं मिथोहितानां क्षेत्रेषु उभयोः देशयोः मध्ये कार्यनीतिकं साहमत्यं व्यापकीकर्तुं ध्यानं केन्द्रीकरिष्यते। उभयोः देशयोः मध्ये सम्भाषणस्य अनन्तरं नैकेषु सन्धिपत्रकेषु हस्ताक्षराणि अपि भविष्यन्ति इति आशास्यते। ध्येयमस्ति यत् प्रधानमन्त्री 17 ब्रिक्स शिखर सम्मेलनात् परं ह्यः रात्रौ ब्राजीलस्य राजधानीं प्राप्तः आसीत्। ब्रासिलिया नगरस्य विमानपत्तने मोदिनः स्वागतार्थं तत्रत्यान् राजनेतॄन् अतिरिच्य भारतीय प्रवासिनः अपि समुपातिष्ठन्त। ब्राजीलदेशे भारतस्य राजदूतः दिनेश भाटिया अवदत् यत् सम्भाषण मन्त्रणायाः पश्चात् भारत ब्राजीलयोः मध्ये 4 सन्धिपत्रकेषु हस्ताक्षराणि भविष्यन्ति इति आशास्यते। After the talks, we are hoping to sign 4 agreements or /MOUs between the two countries, namely on renewable energy, counterterrorism, agricultural research cooperation between ICAR, which is Indian Council for Agricultural Research, and Embrapa of Brazil, and also exchange and mutual protection of confidential information. 15 देशानां स्वीय यात्रायाः अन्तिमचरणे प्रधानमन्त्री नरेन्द्र मोदी नामीबिया देशं प्रस्थास्यति। नामीबिया देशस्य राष्ट्रपतिः नेटुम्बो नन्दी नदैतवा वर्यस्य निमन्त्रणे श्रीमोदी नामीबिया देशस्य विन्डहोक नगरं सम्प्राप्स्यति। ध्येयमस्ति यत् प्रधानमन्त्रिणः मोदिनः नामीबिया देशस्य एषा प्रथमा यात्रा वर्तते। अथ च भारतस्य तृतीय प्रधानमन्त्रिणः नामीबिया यात्रा भविष्यति। अपि च एषा यात्रा 27 वर्षाणाम् अनन्तरं जायते। निजयात्रायाः अवसरे प्रधानमन्त्री नामीबिया देशस्य राष्ट्रपतिना साकं द्वैपाक्षिकं सम्भाषणम् आचरिष्यति। श्रीमोदी नामीबिया देशस्य संसत् सदनेऽपि भाषणं प्रदास्यति। बिहारे महिलानां कृते आरक्षित सर्वकारीय वृत्ति कृते राज्य सर्वकारेण डोमिसाइल इति स्थायि निवास प्रमाणपत्र नीतेः क्रियान्वयनस्य निर्णयः कृतः अस्ति। सम्प्रति सर्वकारीय वृत्तिषु महिला प्रत्याशिनां कृते प्रतिशतं 35% आरक्षणं सुनिश्चितमस्ति। मुख्यमन्त्रिणः नीतीश कुमारस्य अध्यक्षतायाम् अद्य मन्त्रिमण्डलीय समुपवेशने महिलानां कृते डोमिसाइल इति स्थायि निवास प्रमाणपत्र नीतेः क्रियान्वयनस्य निर्णयः स्वीकृतः अभूत्। अतः परं प्रतिशतं 35% आरक्षणस्य लाभः केवलं बिहारस्य स्थायि निवासिनीभ्यः महिला प्रत्याशिनीभ्यः एव प्रदास्यते। एषः प्रस्तावः सामान्य प्रशासन विभागस्य पक्षतः समानीतः आसीत्। बिहारतः बहिस्तात् आगताः महिलाः अनारक्षिताः सामान्य प्रत्याशिन्यः भविष्यन्ति।
आज मंत्रिपरिषद में 43 एजेंडों पर निर्णय हुआ है। सबसे महत्वपूर्ण जो एजेंडा है वह है बिहार में युवा आयोग का गठन करने के संबंध में है। इस आयोग के द्वारा युवाओं से संबंधित जितने कार्य हैं उसके बारे में विचार करेगी। दूसरा, सामान्य प्रशासन से संबंधित एक बहुत महत्वपूर्ण निर्णय है जिसमें बिहार राज्य के सभी सरकारी सेवा संवर्गों में सभी स्तर के एवं सभी प्रकार के पदों पर सीधी नियुक्ति में राज्य की मूल निवासी महिला अभ्यर्थी को ही 35% क्षैतिज आरक्षण अनुमान्य होगा। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि श्रुतिगम्यो भविष्यति। ऋतुविज्ञान विभागेन उक्तं यत् आगामिषु 4 दिवसेषु देशस्य वायव्य भागेषु पश्चिमतटेषु च निरन्तरं प्रचण्ड वृष्टेः सम्भावना वर्तते। ऋतुविभागस्य अनुसारम् अद्य मध्यप्रदेशे प्रचण्ड वृष्टिः भविष्यति। विभागेन आगामिषु 2-3 दिवसेषु पश्चिमबंगे, ओडिशायां, झारखण्डे च अत्यधिक वृष्टेः पूर्वानुमानं कृतमस्ति। आकाशवाण्या सह सम्भाषणं कुर्वन् ऋतुविज्ञान विभागस्य वरिष्ठ वैज्ञानिकः नरेश कुमारः अवदत् यत् पूर्वीय मध्यप्रदेशस्य कृते सुरक्षादृशा रेड अलर्ट इति रक्तसञ्चेतनापि प्रसारितास्ति। We are expecting very heavy rainfall, even extremely heavy rainfall over the central part of country, specifically over Madhya Pradesh. For that, we have given a red alert over East MP. And if you talk about the other joining area, we're expecting heavy rainfall over West Bengal, Odisha, Jharkhand for next 2-3 days. If you talk about Northwest India, presently the monsoon trough is just near normal position. It will slightly shift towards the north of its normal position by tomorrow. As a result, rainfall activity increase and there is a possibility of heavy rainfall over Punjab and Haryana on 9th and 10th. अमेरिका देशस्य टेक्सास नगरे दुरापन्ने भयंकरे जलाप्लवे मृतकानां संख्या 100तोप्यधिका जातास्ति। अथ च अन्वेषणस्य 4थे दिने अधिकसंख्यायां जीवितानाम् अन्वेषणस्य सम्भावनापि क्षीणा जातास्ति। ध्येयमस्ति यत् केर काउंटी इति क्षेत्रे मृतकानां संख्या अधिका आसीत्, यत्र हि मिस्टिक ए क्रिस्टन इत्याख्यं ग्रीष्मकालिकं शिविरं प्रचलति स्म। अत्र हि शिविरे समागताः 28 बालिकाः अपि अस्मिन् जलाप्लवे मृताः सूच्यन्ते। वित्तमन्त्री निर्मला सीतारामन् प्रावोचत् यत् ब्रिक्स देशानां समूहः एकं महत्वपूर्णं संघटनमस्ति। समावेशिता पूर्णस्य बहुपक्षवादस्य अग्रे समुपस्थानार्थम् एषः मुख्यमञ्चः अस्ति। तदपि सविशेषं तदा यदा वैश्विक संस्थाः संकटस्य साम्मुख्यं कुर्वन्त्यो वर्तन्ते। ह्यः रियो डी जेनेरियो नगरे ब्रिक्स देशानां वित्तमन्त्रिणां, केन्द्रीय बैंक अधिशासिनां च समुपवेशनं सम्बोधयन्ती असौ सुदृढ़ दैशिक याच्यानां, विवेकपूर्ण व्यापक आर्थिक प्रबन्धनानां, लक्षित राजकोषीय उपायानां च संयोजनस्य माध्यमेन भारतस्य प्रदर्शित नमनीयता विषये प्रकाशं क्षिप्तवती। रूसदेशीयेन समकक्षेण एंटोन सिलुआनोव वर्येण साकं समनुष्ठिते एकस्मिन् पृथग् उपवेशने वित्तमन्त्री विशेषतः वित्तीय क्षेत्रेण समं न्यू डेवलपमेंट बैंक सम्बद्ध विषयेषु अपि द्वैपाक्षिक सहयोगम् आश्रित्य मन्त्रणां कृतवती। अमुना स्वीय चीन देशीय समकक्षेण लैन फोआन वर्येण साकम् अपि चर्चा समये एतस्मिन् विषये बलं प्रदत्तं यत् भारत चीन देशौ विश्वस्य बृहत्तम तीव्रतम अर्थव्यवस्थारूपेण समावेशीय वैश्विक विकासं, नवाचारं च अग्रे नेतुम् अद्वितीय स्थितौ वर्तेते। शीलातैल प्राकृतिक वातीन्धन मन्त्री हरदीप सिंह पुरी प्रत्यपादयत् यत् भारतस्य ऊर्जा क्षमतानाम् उन्नयनार्थं, विस्तारार्थं च स्वीय विशेषज्ञतायाः लाभ स्वीकरणार्थं नॉर्वे देशे विभिन्न परियोजनानाम् अन्वेषणं कृतमस्ति। अनेन नॉर्वे देशस्य बर्गन नगरे नार्दर्न लाइट्स CO2 टर्मिनल इत्यस्यापि भ्रमणं कृतम्। अपि च क्रीडायां लक्ष्यवेदन क्रीडायाः विश्व चषक स्पर्धायाः 4थे चरणे अद्य रात्रौ स्पेन देशस्य मैड्रिड नगरे दीपिका कुमारी एशिया क्रीडा स्वर्ण पदक विजेत्री ज्योति सुरेखा वेन्नं च भारतस्य प्रतिनिधित्वं करिष्यतः। अस्यां स्पर्धायां 16 सदस्यीयं भारतीयं दलं भागं गृह्णाति।
प्रतियोगितायाम् 49 देशानां 37,300 मितानां क्रीडकानां सहभागिता भविष्यति। स्पर्धा अस्य मासस्य 13 दिनाङ्कपर्यन्तं प्रचलिष्यति इति वार्ताः।